स्वामी समर्थ। नमस्कार स्वामी भक्तांनो, आज आहे मार्गशीर्ष महिन्यातील शनिवार आणि आज आलेला आहे शनी प्रदोष। भगवान शिवांच्या मंत्र साधनेसोबतच आज शनी मंत्राचे श्रवण पठण अवश्य करा। चला तर मग भक्तांनो, या मंत्राला सुरुवात करूया। ओम नीलांजनम समाभासम रविपुत्रं यमाग्रजं छायामातण्डसम्भूतं नं नमामि शनैश्चराय। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामातण्डसम्भूतं नं नमामि शनैश्चराय। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामातण्डसम्भूतं नं नमामि शनैश्चराय। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामातण्डसम्भूतं नं नमामि शनैश्चराय। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामातण्डसम्भूतं नं नमामि शनैश्चराय। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामातण्डसम्भूतं नं नमामि शनैश्चराय। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामातण्डसम्भूतं नं नमामि शनैश्चराय। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामातण्डसम्भूतं नं नमामि शनैश्चराय। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामातण्डसम्भूतं नं नमामि शनैश्चराय। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामातण्डसम्भूतं नं नमामि शनैश्चराय। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामातण्डसम्भूतं नं नमामि शनैश्चराय। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामातण्डसम्भूतं नं नमामि शनैश्चराय। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामातण्डसम्भूतं नं नमामि शनैश्चराय। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामातण्डसम्भूतं नं नमामि शनैश्चराय। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामातण्डसम्भूतं नं नमामि शनैश्चराय। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामातण्डसम्भूतं नं नमामि शनैश्चराय। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं। छायामातण्डसम्भुतं नं नमामि शनैश्चराय। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामातण्डसम्भुतं नं नमामि शनैश्चराय। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामातण्डसम्भुतं नं नमामि शनैश्चराय। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामातण्डसम्भुतं नं नमामि शनैश्चराय। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामातण्डसम्भुतं नं नमामि शनैश्चराय। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामातण्डसम्भुतं नं नमामि शनैश्चराय। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामातण्डसम्भुतं नं नमामि शनैश्चराय। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामातण्डसम्भुतं नं नमामि शनैश्चराय। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामातण्डसम्भुतं नं नमामि शनैश्चराय। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामातण्डसम्भुतं नं नमामि शनैश्चराय। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामातण्डसम्भुतं नं नमामि शनैश्चराय। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामातण्डसम्भुतं नं नमामि शनैश्चराय। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामातण्डसम्भुतं नं नमामि शनैश्चराय। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामातण्डसम्भुतं नं नमामि शनैश्चराय। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामातण्डसम्भुतं नं नमामि शनैश्चराय। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामातण्डसम्भुतं नं नमामि शनैश्चराय। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामातण्डसम्भुतं नं नमामि शनैश्चराय। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामातण्डसम्भुतं नं नमामि शनैश्चराय। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामातण्डसम्भुतं नं नमामि शनैश्चराय। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामातण्डसम्भुतं नं नमामि शनैश्चराय। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामातण्डसम्भुतं नं नमामि शनैश्चराय। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामातण्डसम्भुतं नं नमामि शनैश्चराय। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामातण्डसम्भुतं नं नमामि शनैश्चराय। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामातण्डसम्भुतं नं नमामि शनैश्चराय। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामातण्डसम्भुतं नं नमामि शनैश्चराय। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामातण्डसम्भुतं नं नमामि शनैश्चराय। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामातण्डसम्भुतं नं नमामि शनैश्चराय। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामातण्डसम्भुतं नं नमामि शनैश्चराय। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामातण्डसम्भुतं नं नमामि शनैश्चराय। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामातण्डसम्भुतं नं नमामि शनैश्चराय। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामातण्डसम्भुतं नं नमामि शनैश्चराय। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामातण्डसम्भुतं नं नमामि शनैश्चराय। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामातण्डसम्भुतं नं नमामि शनैश्चराय। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामातण्डसम्भुतं नं नमामि शनैश्चराय। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामातण्डसम्भुतं नं नमामि शनैश्चराय। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामातण्डसम्भुतं नं नमामि शनेश्चराय। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामातण्डसम्भुतं नं नमामि शनेश्चराय। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामातण्डसम्भुतं नं नमामि शनेश्चराय। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामातण्डसम्भुतं नं नमामि शनेश्चराय। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामातण्डसम्भुतं नं नमामि शनेश्चराय। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामातण्डसम्भुतं नं नमामि शनेश्चराय। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामातण्डसम्भुतं नं नमामि शनेश्चराय। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामातण्डसम्भुतं नं नमामि शनेश्चराय। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामातण्डसम्भुतं नं नमामि शनेश्चराय। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामातण्डसम्भुतं नं नमामि शनेश्चराय। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामातण्डसम्भुतं नं नमामि शनेश्चराय। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामातण्डसम्भुतं नं नमामि शनेश्चराय। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामातण्डसम्भुतं नं नमामि शनेश्चराय। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामातण्डसम्भुतं नं नमामि शनेश्चराय। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामातण्डसम्भुतं नं नमामि शनेश्चराय। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामातण्डसम्भुतं नं नमामि शनेश्चराय। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामातण्डसम्भुतं नं नमामि शनेश्चराय। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामातण्डसम्भुतं नं नमामि शनेश्चराय। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामातण्डसम्भुतं नं नमामि शनैश्चराय। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामातण्डसम्भुतं नं नमामि शनैश्चराय। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामातण्डसम्भुतं नं नमामि शनैश्चराय। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामातण्डसम्भुतं नं नमामि शनैश्चराय। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामातण्डसम्भुतं नं नमामि शनैश्चराय। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामातण्डसम्भुतं नं नमामि शनैश्चराय। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामातण्डसम्भुतं नं नमामि शनैश्चराय। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामातण्डसम्भुतं नं नमामि शनैश्चराय। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामातण्डसम्भुतं नं नमामि शनैश्चराय। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामातण्डसम्भुतं नं नमामि शनैश्चराय। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामातण्डसम्भुतं नं नमामि शनैश्चराय। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामातण्डसम्भुतं नं नमामि शनैश्चराय। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामातण्डसम्भुतं नं नमामि शनैश्चराय। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामातण्डसम्भुतं नं नमामि शनैश्चराय। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामातण्डसम्भुतं नं नमामि शनैश्चराय। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामातण्डसम्भुतं नं नमामि शनैश्चराय। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामातण्डसम्भुतं नं नमामि शनैश्चराय। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामातण्डसम्भुतं नं नमामि शनैश्चराय। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामातण्डसम्भुतं नं नमामि शनैश्चराय। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामातण्डसम्भुतं नं नमामि शनैश्चराय। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामातण्डसम्भुतं नं नमामि शनैश्चराय। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामातण्डसम्भुतं नं नमामि शनैश्चराय। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामातण्डसम्भुतं नं नमामि शनैश्चराय। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामातण्डसम्भुतं नं नमामि शनैश्चराय। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामातण्डसम्भुतं नं नमामि शनैश्चराय। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामातण्डसम्भुतं नं नमामि शनैश्चराय। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामातण्डसम्भुतं नं नमामि शनैश्चराय। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामातण्डसम्भुतं नं नमामि शनैश्चराय। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामातण्डसम्भुतं नं नमामि शनैश्चराय। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामातण्डसम्भुतं नं नमामि शनैश्चराय। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामातण्डसम्भुतं नं नमामि शनैश्चराय। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामातण्डसम्भुतं नं नमामि शनैश्चराय। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामातण्डसम्भुतं नं नमामि शनैश्चराय। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामातण्डसम्भुतं नं नमामि शनैश्चराय। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामातण्डसम्भुतं नं नमामि शनैश्चराय। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामातण्डसम्भुतं नं नमामि शनैश्चराय। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामातण्डसम्भूतं नं नमामि शनैश्चराय। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामातण्डसम्भूतं नं नमामि शनैश्चराय। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामातण्डसम्भूतं नं नमामि शनैश्चराय। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामातण्डसम्भूतं नं नमामि शनैश्चराय। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामातण्डसम्भूतं नं नमामि शनैश्चराय। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामातण्डसम्भूतं नं नमामि शनैश्चराय। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामातण्डसम्भूतं नं नमामि शनैश्चराय। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामातण्डसम्भूतं नं नमामि शनैश्चराय। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामातण्डसम्भूतं नं नमामि शनैश्चराय। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामातण्डसम्भूतं नं नमामि शनैश्चराय।